नमस्ते सर्वेषं रुद्रवार्तां प्रति स्वागतम्। कोलंबियायाः आमेज़न वनपतिताः छात्राः प्रत्यागताः। चत्वारिंशत् दिनानाम् अनन्तरमेव छात्राः प्राप्ताः। कोलंबियायाः राष्ट्रपतिरेव वृत्तान्तमेतम् उद्घोषितवान्। दुर्घटसाहचर्याणि अतीतवत्सु बालेषु एकवयस्कोऽपि कश्चन अस्तीति अद्भुतस्य विषयः। मे मासस्य प्रथमे दिनाङ्के एव स्वपितरं द्रष्टुं मात्रा सह इमे बालाः लघुविमानेन प्रस्थितवन्तः। तच्च विमानं साङ्केतिकसमस्याभिः आमेज़न् वनेषु पतितं। माता वैमानिकश्च मरणं प्राप्तवन्तौ। कुटोटोय् गोत्रविभागीयाः भवन्ति एते बालाः। ते च ह्रस्वयात्रार्थं लघुविमानान्याश्रयन्ति। एते वनचारिणः भवन्तीति कारणेन बालेषु ज्येष्ठः वनविषये वनजीवनविषये च ज्ञानवान् आसीत्। परस्परसहयोगेन धैर्येण चैव ते रक्षां प्राप्तवन्तः।